प्रकीर्णबद्धदिः विदौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयस्साधनम् आम्नातं तत्पदत्रं तदास्तु मे विदौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयस्साधनम् आम्नातं तत्पदत्रं तदास्तु मे मधुरस्मितरम्यमौक्तिकश्रीः विशसी व्यञ्जितमञ्जुलप्रणादा सह रङ्गनृपेण वासगेहं तनुमध्या मणिपादुके त्वमेका शुभशब्दविशेषसंश्रिताभिः भवती सौरिपधावनिक्रियाभिः अनुतिष्ठति नो नमाश्रितानाम् अखिलोपद्रव शान्तिकं नवीनम् मणिभिर्मधुवैरिपादरक्षे भवती विक्रमणे प्रवर्धमाना युगपद्भवतां युगान्तकाले दिवि लक्ष्मीं विदते दिवाकराणाम् मञ्जुस्वनां मणिमयूखकलापिनीं त्वां दृष्ट्वा कबर्दसविधे विनिवेश्यमाना गूढीभवन्ति गरुडध्वजपादरक्षे पुत्कारवन्ति पुरवैरिविभूषणानि मध्ये परिस्फुरितनिर्मलचन्द्रतारा प्रान्तेषु रत्ननिकरेण विचित्रवर्णा पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं चक्षुर्वशीकरणयन्त्रविशेषशङ्खा पादेन रङ्गनृपते परिभुज्यमाना मुक्ताफलप्रकटितश्रमवारिबिन्दुः उत्कण्टका मणिमयूखशतैरुदग्रैः सीत्कारिणीव चरणावनिसिञ्जितैस्त्वम् दूरप्रसारितकरानिनधैर्मणीनाम् आयादिदैत्य रिपुरिद्य सकृद्भ्रुवाणा दैत्येश्वरान् अभिमुखान् जनितानुकम्पा मन्ये निवारयसि माधवपादुके त्वम् अच्छेत्यरश्मिनियतक्रमरत्नधुर्या निष्कम्बकुभरनिभं तदधिप्रतीकम् क्रीडागदेषु मधुजित्पदपद्मलक्ष्म्या कर्णीरतस्त्वमसि काञ्चनपादरक्षे मञ्जुस्वनामरतकोपलमेचकाङ्की शोणास्मतुण्डरुचिरा मणिपादुके त्वं पद्माविहाररसिकस्य परस्य यूनक पर्यायतां भजसि पञ्जरशारिकाणाम् शोणाबलैश्चरणरक्षिणि संश्रितेषु चायात्मना मरतकेषु तवावघाटः अन्वेति सौरिरभितफलपङ्क्तिशोभिन् आत्मानमेव शयितुं वटपद्रमध्ये स्फीतं पदावनि तव स्नपनार्द्रमूर्तेः आसाकरं ततम् अभूत् मणिरश्मिजालम् लीलोचितं रघुसुतस्य सरव्यमासन् यातूनि यस्य वलयेन विवेष्टितानि
रत्नांशुभिस्तव तथा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु आकस्मिकागतम् अदर्शि महौषधित्वं साकेतपत्तनसमीबृहां द्रुमाणाम् रामे वनं दशरथे च दिवं प्रयाते निर्धूतविश्वतिमिरा सहसा बभूव भूयिष्ठरत्नकिरणा भवती रघूणां भूयप्रतापतपनोदयपूर्वसन्ध्या प्रीतेन देवि विभुना प्रतिपादनीयाम् पादावनि प्रतिपदोदितमञ्जुनादां विद्यां विदुर्भगवतः प्रतिपादनार्हां पारायणागमपयोनिधिपारकास्त्वाम् मुक्तां सुकेसरवती स्थिरवज्रदंष्ट्रा प्रह्लादसम्पत् अनुरूपहिरण्यभेदा मूर्तिस्त्रियो भवति माधवपादरक्षे नाथस्य नूनमुचिता नरसिंहमूर्तेः सम्भावयन्ति कवयश्चतुरप्रचारां मञ्जुस्वनां महितमौक्तिकपत्रलाङ्गीं स्वाधीनसर्वभुवनां मणिपादुके त्वां रङ्घातिराजपदपङ्कजराजहंसी मुक्तामयूकरुचिरां मणिपादरक्षे मञ्जुस्वनां मणिभिराहितवर्णवर्गां मन्ये मुकुन्दपदपद्ममधुव्रतीनाम् अन्याम् अकृत्रिमगिराम् अतिदेवतां त्वाम् आसाद्य केकयसुधा वरदानमूलं कालं प्रदोषम् अनिरीक्ष्य रमासहायम् मञ्जुप्रणादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनम् अवर्तयस्त्वम् वैढूर्यरम्यसलिला महिता छायावती मरतकोपलरश्मिजालैः अश्रान्तमोहपदवीपदिकस्य जन्तोः विश्रान्तिभूमिरिव शौरिपदावनित्वम् आद्यो रघुच्युतिभुजाम् अभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः मन्दीचकारतपनो व्यपनीतभीतिः मन्दोदरी वदनचन्द्रमसो मयूकान् मान्या समस्तजगतां मणिभङ्गनीला पादे निसर्गघटिता मणिपादुके त्वम् अन्तःपुरेषु ललितानि गतागतानि चायेव नृपतेरनुवर्तते त्वम् रङ्गादिराजपदपङ्कजम् आश्रयन्ती हैमी स्वयं परिगता हरिनीलरत्नैः सम्भाव्यसे सुकृतिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुधाधरण्योः अभ्यर्चितासु मनसां निवहैरजस्रं मुक्तारुणोपलनकाङ्गुलिपल्लवश्रीः श्रेयस्करी मुरभितश्चरणद्वयीव कान्तिं समाश्रयसि काञ्चनपादुके त्वम् निर्मृष्ट्रगाध्ररुचिरा मणिपादुके त्वं स्नातानुलेपसुरभिर्नवमाल्यचित्रा
प्राप्ते विहारसमये भजसे मुरारे पादारविन्दपरिभोगम् अनन्यलभ्यम् नाधे पदावनि तथा तव सन्निवेशे निर्वेशनघ्रमम् असख्य स अपार्श्यकीशुः यैरेव लोचनसतैरभिवीक्षते त्वां तैरेव पन्नकपतिस्तुतिमान् बभूव पाधावनिस्फुटमयूकसहस्रदृश्या विष्णोपदेन भवति विहितप्रचारा त्वद्भक्तियन्त्रितजनप्रथमस्य शम्भोः वैकर्तनीम् अनुकरोति विहारमूर्ति राज्ये वनेऽपि रघुवीरपदोचितायाः संसृतगौतमवधू परिरक्षणं ते मन्ये समाहितधियो मणिपादुके त्वां मूर्ध्ना भजन् अनुदिनं मुनिधर्मधाराः त्वाम् आश्रितो मणिमयूखसहस्रदृश्यां त्वत्सिञ्जितेन सह रङ्गपतिः समुद्यन् आसङ्ख्यते सुमतिभिर्मणिपादरक्षेन् विद्यासखः सवितृमण्डलमध्यवर्ती रत्नाश्रितैः हरिपदं मणिपादुके त्वं पृष्ट्वा करैः श्रुतिरसायनमञ्जुनादा तत्त्वं तदेतत् इति बोधयसीव सम्यक् वेदान् प्रतारितवतो विविधान् कुदृष्टीन् आनन्दसुप्रणयिनाम् अनघप्रसादा रङ्गातिराजपदरक्षिणि रत्नभासा यस्ते मुहुर्निजभरे स्थिरतां भजन्त्याः वर्णां सुखं वितरसीव वसुन्धरायाः त्वं चित्रभानुरसि रत्नविशेषयोगात् भूम्ना निजेन परिपुष्यसि पावकत्वं स्वेनैव शौरिचरणावनिचन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः प्रौढप्रवालरुचिरा भुवनैकवन्द्या रङ्गातिराजचरणावनिरम्यचन्द्रा संभिन्नमौक्तिकरुचि सततं प्रजानां तापात्ययं दिशसि तारकितेव सन्ध्या रङ्गेश्वरस्य पुरतो मणिपादुके त्वं रत्नांशुभिर्विगिरसि स्फुटभक्तिबन्धा पादौ विहारयितुम् अद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम् आसन्नवृद्धिरवरोधगृहेषु सौरेः आपादयस् अनुपदं परवर्णिनीनाम् आलग्नरत्नकिरणा मणिपादुके त्वं मञ्जुस्वना मदनबाणनिकर्षसङ्घाम् पर्याप्तमौक्तिकनखा स्फुटपद्मरागा रेखाविशेषरुचिरा ललितप्रचारा रङ्गातिराजपदयोर्मणिपादुके त्वं सायुज्यम् आश्रितवतीव समस्तवन्द्या प्राप्ताभिषेका मणिपादुके त्वं प्रदीप्तरत्ना रघुराजधान्याः प्रदक्षिणप्रक्रमणात् अकार्चिः प्राकारम् आग्नेयम् इव प्रभाविः रत्नासने राघवपादरक्षे प्रदीप्यमानास्तव पद्मरागाः
प्रायो नरेन्द्रान् भरतस्य जेतुः प्रतापवन्नेरभवन् प्ररोहाः शुभप्रणादा भवति श्रुतीनां कण्ठेषु वैकुण्ठपतिं वराणाम् बध्नासि नूनं मणिपादरक्षे मङ्गल्यसूत्रं मणिरश्मिजालैः विचित्रवर्णा श्रुतिरम्यशब्दा निषेव्यसेनागसधां शिरोभिः मधुद्विषस्त्वं मणिपादरक्षे श्रेयस्करी शासनपत्रिकेव